विद्यमानाया अष्टाधिक 100 व्याख्यानमालाया अद्य द्वितीयव्याख्यानं वर्तते। अतः पुनः सर्वेषां स्वागतम् अस्ति। अवसरे अस्मिन् अस्माकं मध्ये समुपस्थिताः सन्ति अस्माकं कुलगुरवः आचार्यः प्रह्लादराज जोशीवर्यः, तथा च उपस्थिताः सन्ति सर्वदर्शनविभागस्य विभागाध्यक्षः आचार्य डॉक्टर रंजित कुमार तिवारी महाभागा, अन्ये आचार्याः, गुरुचरणाः, शोधछात्राः, विद्यार्थिनः च अत्र विशेषतयाः उपस्थिताः सन्ति। अस्य व्याख्यानमालायाः मुख्यवक्तारः केन्द्रीय संस्कृत विश्वविद्यालय एकलव्य परिसरस्य वेदान्तविभागस्य आचार्यः, नैकशास्त्रपारङ्गताः, कितघोरपरिश्रमः महन्तः वेदान्तिनः आचार्यः डॉक्टर शेखर जीएन महोदयः। आचार्यैः यः एव प्रथम व्याख्याने अतीव सुष्ठुतया वेदान्तसारस्य अनुबन्धविषये पाठितम्। अतः अद्य तस्यैव ग्रन्थस्य द्वितीयव्याख्यानम् इदानीम् आरभ्यते। अतः अहम् आचार्यान् श्रद्धां प्रणति पुरस्सरम् अद्यतनीयस्य व्याख्यानम् आरम्भः कर्तुम् अनुरुध्ये। धन्यवादः। शारदा शारदाम्भोज वदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं क्रियात्। श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करम्। अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानमखिलाधारमाश्रये भीष्टसिद्धये। अत्र उपस्थिताः आदरणीयाः कुलपतिवर्याः, व्याख्यानमालायाः संयोजकाः डॉक्टर रणजित् तिवारी वर्याः, डॉक्टर सुधाकर मिश्रवर्याः, अन्ये च अध्यापकाः, श्रोतारश्च सर्वेभ्यः प्रणामाः। गतदिने वेदान्तशास्त्रस्य अनुबन्धचतुष्टयम् अस्माभिः अवलोकितम्। जीवब्रह्मैक्यं वेदान्तशास्त्रस्य विषयः। जीवब्रह्मैक्यज्ञानं प्रयोजनं। जीवब्रह्मैक्यज्ञानात् मोक्षः भवति, अतः मोक्षः प्रयोजनं। मोक्षं यः इच्छति सः अधिकारी। तर्हि मुमुक्षुणा अधिकारिणा ब्रह्मज्ञानप्राप्त्यर्थं किं कर्तव्यम् इति अग्रे ग्रन्थकारैः उच्यते। अयमधिकारी जननमरणादि संसार अनलतप्तो दीप्तशिरा जलराशिमिव उपहारपाणिः श्रोत्रियं ब्रह्मनिष्ठं गुरुमुपसृत्य तमनुसरति इति ग्रन्थपङ्क्तिः वर्तते। अधिकारी गुरोः समीपं गच्छति ब्रह्मज्ञानप्राप्त्यर्थं। तत्र दृष्टान्तः उक्तः दीप्तशिरा जलराशिमिव। आतपेन दग्धमस्तकः दाह उपशमनार्थं यथा शीतलं जलम् अनुसरति, तद्वत् जननमरणादि संसार अनलतप्तः। संसार एव अनलः, अग्निः। यथा अग्निः अस्मान् दहति, तद्वत् संसारः अपि अस्मान्, संसारः यद्यपि दुःखरूपः, जननमरणादि संसार इत्युक्तं। जननं मरणम् आदिपदेन रोगादीनां ग्रहणं। संसारः दुःखात्मकः, तापत्रयम् इत्युच्यते। तापत्रयेण संतप्तः संसारात् यः निवृत्तिम् इच्छति सः तादृशः अधिकारी। उपहारपाणिः श्रोत्रियं ब्रह्मनिष्ठं
गुरुमुपसृत्य तमनुसरति। गुरोः समीपं सः गच्छति। कथं गच्छति इत्यपि सूचितम्। उपहारपाणि, उपहारः, उपायनम्, उपहारः पाणौ यस्य सः उपहारपाणिः। रिक्तहस्तेन न गन्तव्यम्। फलं पुष्पं यत्किञ्चित् उपायनरूपेण गुरोः कृते दातव्यम्। अतः उपहारपाणिः सः श्रोत्रियं ब्रह्मनिष्ठं गुरुसमीपं गत्वा तम् अनुसरति इत्यस्ति। अत्र गुरुः कथं भवेत् इत्यपि सूचितं। श्रोत्रियः, श्रोत्रिय इत्यनेन अधीतवेदः, वेदाध्ययेन सम्पन्नः भवेत् गुरुः। तावदेव न ब्रह्मनिष्ठः, ब्रह्मज्ञानी भवेत्। कश्चित् ब्रह्मज्ञानी एव ब्रह्मणः उपदेशं कर्तुं शक्नोति। अतः गुरोः अपि अत्र लक्षणं सूचितं। श्रोत्रियः ब्रह्मनिष्ठः यः गुरुः, तम् उपसृत्य वेदाध्ययनं वा शास्त्राध्ययनं वा गुरुमुखादेव भवेत् इति सर्वे जानन्ति। आचार्यवान् पुरुषो वेद इति उपनिषदि अस्ति। यः आचार्यवान् भवति पुरुषः, स एव ब्रह्म ज्ञातुं शक्नोति। अतः गुरुमुखादेव शास्त्राध्ययनं कर्तव्यम्। तत्र श्रुतिप्रमाणमपि दर्शितं। समित्पाणिः श्रोत्रियं ब्रह्मनिष्ठम् इति श्रुतिः अत्र प्रमाणम्। एवं सः गुरोः समीपं गच्छति। सः अग्रे अस्ति। स परमकृपया अध्यारोप अपवादन्यायेन येनमुपदिशति तस्मै स विद्वान् उपसन्नाय प्राह इत्यादि श्रुतेः। तादृशः श्रोत्रियः ब्रह्मनिष्ठः यः गुरुः, सः परमकृपया येनम् अध्यारोप अपवादन्यायेन यः शिष्यः समीपम् आगतः, तस्मै गुरुः ब्रह्मस्वरूपम् उपदिशति। अत्र अध्यारोप अपवादन्यायेन इति उक्तम्। अध्यारोप अपवादन्यायः वेदान्तशास्त्रे प्रसिद्धः। पूर्वमेव तत्र मङ्गलश्लोके अवाङ्मनसगोचरम् इति ब्रह्मणः विशेषणं दत्तम्। ब्रह्म वागिन्द्रियस्यापि विषयः न भवति। अतः साक्षात् ब्रह्म वक्तुं न शक्यते। इदानीं गुरुः ब्रह्मणः उपदेशं करोति, किन्तु वाक् इन्द्रियस्य ब्रह्म विषयः न भवति। अतः ब्रह्मणः उपदेशः कथं कर्तव्यः? ब्रह्मणः इन्द्रियातीतत्वात् केनापि इन्द्रियेण ब्रह्म श्रोतुं वा ज्ञातुं द्रष्टुं वा अथवा मनसा चिन्तयितुं वा न शक्यते। अतः तथापि ब्रह्मणः उपदेशः अत्र कर्तव्यः। ब्रह्मज्ञानादेव मोक्षः भवति। अतः अत्र कश्चन उपायः वेदान्तशास्त्रे वर्तते, अध्यारोप अपवादः इति। अध्यारोप अपवादाभ्यां निष्प्रपञ्चं प्रपञ्चते इति पङ्क्तिरस्ति। निष्प्रपञ्चम् अद्वितीयं ब्रह्म अध्यारोप अपवादाभ्यां प्रतिपाद्यते वेदान्तशास्त्रे। तर्हि अध्यारोपः कः, अपवादः कः इति अग्रे ग्रन्थकारैः उच्यते। एवं तत्र गुरुः शिष्याय ब्रह्मणः उपदेशं करोति। अग्रे अध्यारोपः कः इति ग्रन्थकारैः उच्यते। असर्पभूतायां रज्जौ सर्पारोपवत् वस्तुनि अवस्त्वारोपः अध्यारोपः। अध्यारोपः इति शब्दस्य अर्थः अत्र वर्णितः। अवस्तुनि वस्त्वारोपः, वस्तुनि अवस्त्वारोपः, वस्तुनि अवस्त्वारोपः अध्यारोपः। आरोपः इति शब्दस्य अतस्मिंस्तद्बुद्धिः आरोपः इत्युच्यते। अथवा अध्यासः, भ्रमः इत्यादि शब्दाः अपि सन्ति। अतस्मिन् तद्बुद्धिः, न तस्मिन् अतस्मिन्। अत्र दृष्टान्तः उक्तः, असर्पभूतायां रज्जौ सर्पारोपवत्। अत्र वस्तु भवति रज्जु, तत्र अवस्तुनः सर्पस्य आरोपः क्रियते। अवस्तुनि
वस्तुनि अवस्तुनः आरोपः। आरोपस्य लक्षणं मया उक्तम्, अतस्मिन् तद्बुद्धिः, न तस्मिन् अतस्मिन्। अर्थात् अत्र रज्जुः रज्जुरेव, रज्जुः सर्पः न भवति, किन्तु असर्पभूतायां रज्जौ अतस्मिन् तद्बुद्धिः, सर्पबुद्धिः यदा भवति सः भ्रमः इत्युच्यते। एवम् अत्र ब्रह्मणि प्रपञ्चस्य आरोपः क्रियते। मया पूर्वमेव उक्तं, साक्षात् ब्रह्मणः प्रतिपादनं कर्तुं न शक्यते, ब्रह्म निर्गुणम्। इदानीं गन्धवती पृथिवी इति पृथिव्याः लक्षणम् उच्यते। पृथिव्यां गन्धः इति कश्चन गुणः वर्तते, अतः यत्र गन्धः अस्ति सा पृथिवी इति वक्तुं शक्यते। तद्वत् ब्रह्मणि कोऽपि गुणः नास्ति अथवा केऽपि धर्माः न सन्ति, अतः साक्षात् इदं ब्रह्म इति वक्तुं न शक्यते। अतः निषेधमुखेन ब्रह्मणः प्रतिपादनम् उपनिषत्सु क्रियते। अत्र आदौ ब्रह्मणि प्रपञ्चस्य आरोपः क्रियते। इदानीं प्रपञ्चः अस्माभिः अनुभूयते, अतः प्रपञ्चः अस्ति इति अस्माभिः ज्ञायते। अत्र कदाचित् प्रश्नः भवतां मनसि स्यात्, प्रपञ्चस्य मिथ्यात्वम् उच्यते खलु वेदान्तशास्त्रे, किन्तु प्रपञ्चः अस्माभिः अनुभूयते, सुखं दुःखं सर्वमपि अस्माभिः अनुभूयते। प्रपञ्चः प्रत्यक्षगोचरः, प्रत्यक्षप्रमाणेनैव प्रपञ्चः दृश्यते। तर्हि कथं प्रपञ्चस्य मिथ्यात्वम् उच्यते इति चेत्, अत्र मिथ्या इत्यस्य असत् इति नार्थः। मिथ्या इत्यनेन प्रपञ्चः नास्ति इति नार्थः। यथा असत् गगनकुसुमम् असत् इत्युच्यते। गगनकुसुमम् इति वस्तु किमपि नास्ति, गगनकुसुमं केनापि कुत्रापि न दृष्टं। तद्वत् जगत् असत् इति अस्माभिः नोच्यते। असत् अन्यत्, मिथ्या इति शब्दस्य अर्थः अन्यः। प्रपञ्चस्य अस्माभिः मिथ्यात्वम् उच्यते, पारमार्थिकसत्यत्वं प्रपञ्चस्य नास्ति इत्यर्थः। किन्तु व्यावहारिकसत्यत्वं प्रपञ्चस्य अस्ति। व्यावहारिकदशायां प्रपञ्चः सत्य एव। अत्र त्रिविधा सत्ता वेदान्तशास्त्रे उच्यते, पारमार्थिकत्वं, व्यावहारिकत्वं, प्रातिभासिकत्वम् इति। तत्र पारमार्थिकत्वं केवलं ब्रह्मणः भवति, त्रिकालाबाध्यत्वं पारमार्थिकत्वं। ब्रह्मणः कदापि बाधः न भवति, अतः पारमार्थिकत्वं ब्रह्मणः। व्यावहारिकत्वं नाम ब्रह्मज्ञानेतर अबाध्यत्वं। प्रपञ्चस्य अस्माभिः व्यावहारिकसत्यत्वम् अङ्गीक्रियते, प्रपञ्चस्य बाधः केवलं ब्रह्मज्ञानेन भवति। ब्रह्मज्ञानेतर अबाध्यत्वम्, अन्येन बाधः न भवति। अतः ब्रह्मज्ञानं यदा भवति तदानीं संसारस्य निवृत्तिः। प्रपञ्चस्य कारणम् अज्ञानं, ब्रह्मज्ञानेन अज्ञानस्य निवृत्तिः, तेन अज्ञानकार्यस्य संसारस्य अथवा प्रपञ्चस्यापि निवृत्तिः भवति। अतः ब्रह्मज्ञानपर्यन्तं तु प्रपञ्चस्य बाधः नास्ति। तेन प्रपञ्चस्य व्यावहारिकदशायाम् अथवा ब्रह्मज्ञानात् पूर्वम् अज्ञानदशायां सत्यत्वम् अस्ति। एवं प्रातिभासिकत्वं नाम ब्रह्मज्ञानेतरबाध्यत्वं। ब्रह्मज्ञानेनैव प्रातिभासिकपदार्थस्य बाधः भवति इति नास्ति। उदाहरणार्थं शुक्तौ रजतभ्रमः भवति, तत्र रजतज्ञानस्य बाधः शुक्तिज्ञानेन भवति। एवमेव स्वप्नप्रपञ्चस्यापि प्रातिभासिकत्वम् उच्यते। स्वप्नप्रपञ्चस्य बाधः ब्रह्मज्ञानेन भवति इति नास्ति, अतः ब्रह्मज्ञानेतरबाध्यत्वं प्रातिभासिकत्वम्, एवं त्रिविधं सत्त्वम् अङ्गीक्रियते। प्रपञ्चस्य व्यावहारिकसत्यत्वम् अस्ति। अतः इदानीं प्रपञ्चः अस्ति, प्रपञ्चः अस्माभिः अनुभूयते अज्ञानदशायाम्। अस्य प्रपञ्चस्य उत्पत्तिरपि अस्ति, नाशः अपि अस्ति, अतः प्रपञ्चः कार्यम्। अस्य किञ्चित् कारणम् अवश्यं भवेत्, तत् ब्रह्म इति उपनिषत्सु प्रतिपाद्यते। इदानीं साक्षात् ब्रह्म वक्तुं न शक्यते चेदपि ब्रह्म जगत्कारणम् इति प्रत्यक्षगोचरस्य प्रपञ्चस्य ब्रह्मणि आरोपः क्रियते। अनन्तरं
इदानीं प्रपञ्चः ब्रह्मणि आरोपितः, तत्रैव तस्य अपवादः अपि क्रियते। अपवादः नाम निषेधः, नेति नेति इति श्रुतिवाक्यमस्ति। यत्र प्रपञ्चस्य आरोपः कृतः तत्रैव प्रपञ्चस्य निषेधः अपि क्रियते। तेन ब्रह्म अवशिष्टं भवति। तत् अस्माभिः ज्ञातव्यमस्ति। निष्प्रपञ्चं यत् अद्वितीयं ब्रह्म, तस्य प्रतिपादनम् उपनिषत्सु क्रियते। यदि ब्रह्मणि प्रपञ्चस्य आरोपः न क्रियते तर्हि प्रपञ्चः अन्यत्र क्वचित् भवति, प्रपञ्चस्य कारणम् अन्यत् किञ्चित् वक्तव्यं। तदानीं ब्रह्मणः निष्प्रपञ्चत्वं वक्तुं न शक्यते, ब्रह्मणः अद्वितीयत्वं वक्तुमपि न शक्यते। ब्रह्म भिन्नम् अन्यत् किञ्चित् प्रपञ्चस्य कारणभूतम् अस्ति इति अद्वैतहानिः भवति। अतः ब्रह्मणः निष्प्रपञ्चत्वं वक्तुं ब्रह्ममात्रं सत्यम्, अन्यत् सर्वं मिथ्या इति अन्यस्य मिथ्यात्वं वक्तुं, ब्रह्मणः अद्वितीयत्वं वक्तुं ब्रह्मण्येव प्रपञ्चस्य आरोपः क्रियते, पुनः तत्रैव तस्य निषेधः अपि क्रियते। कार्यं सर्वदा कारणेव भवति, घटः मृत्तिकायामेव भवति। तद्वत् प्रपञ्चस्य कारणं ब्रह्म, अतः ब्रह्मणि प्रपञ्चः भवति, पुनः तत्रैव तस्य निषेधः क्रियते इति तस्य मिथ्यात्वं। तेन अन्यत्र कुत्रापि प्रपञ्चः भवितुं नार्हति, प्रपञ्चस्य कारणमपि अन्यत् किञ्चित् नास्ति, अतः ब्रह्मणः अद्वितीयत्वं निष्प्रपञ्चत्वं सिद्ध्यति। अतः अत्र अध्यारोपः क्रियते, ब्रह्मणि प्रपञ्चस्य अध्यारोपः क्रियते। तत्र दृष्टान्तः अपि उक्तः, असर्पभूतायां रज्जौ सर्पारोपवत्। अत्र वस्तुनि अवस्तुनः आरोपः इत्युक्तं। वस्तु सच्चिदानन्द अनन्ताद्वयं ब्रह्म, ब्रह्मणः स्वरूपं पूर्वमेव उक्तं, सच्चिदानन्दस्वरूपं यत् ब्रह्म तत् वस्तु। वस्तु इत्यनेन यस्य कदापि बाधः न भवति तत् वस्तु इत्युच्यते। वस्तु भवति अत्र ब्रह्म। तत्र अवस्तुनः आरोपः क्रियते। अवस्तु अज्ञानादि सकल जडसमूहो अवस्तु। अवस्तु इत्यनेन यस्य आरोपः क्रियते तत् अवस्तु। अज्ञानं पुनः तस्य कार्यं यत् जगत् तु प्रपञ्चः, प्रपञ्चस्य अत्र ब्रह्मणि आरोपः क्रियते। अयम् अध्यारोपः। एवं जगतः कारणम् अज्ञानम्, अज्ञानवशादेव जगत् भासते। इदानीं शुक्तौ रजतभ्रमः भवति, रजतभ्रमस्य कारणं शुक्त्यज्ञानं, शुक्तिविषयकम् अज्ञानं रजतभ्रमस्य कारणम्। एवमेव ब्रह्मणि प्रपञ्चस्यापि भ्रमः भवति, तत्र कारणम् अज्ञानम्। अज्ञानवशादेव अहं कर्ता, अहं भोक्ता, अहं सुखी, अहं दुःखी इत्यादि रूपेण संसारः अस्माभिः अनुभूयते। अतः जगतः कारणम् अज्ञानं, तदपि अत्र ब्रह्मणि आरोपितम्। अज्ञानादि सकल जडसमूहः, सकल जडसमूहः इत्यनेन प्रपञ्चः विवक्षितः। एवम् अत्र अध्यारोपः। अत्र अज्ञानम् इति शब्दः आगतः, तस्य लक्षणमपि ग्रन्थकारैः अग्रे उच्यते। अज्ञानं तु सदसद्भ्याम् अनिर्वचनीयं त्रिगुणात्मकं ज्ञानविरोधी भावरूपं यत्किञ्चिदिति वदन्ति अहमज्ञ इत्याद्यनुभवात् देवात्मशक्तिं सगुणैर्निगूढाम् इत्यादि श्रुतेश्च। एवं प्रकारेण अज्ञानस्य अत्र लक्षणं ग्रन्थकारैः वर्णितम्। अज्ञानं माया, अविद्या, प्रकृतिः इत्यादि शब्दाः सन्ति। सर्वेषां शब्दानाम् अर्थः समानः। क्वचित् माया इत्युच्यते अथवा अविद्या इत्युच्यते, अत्र अज्ञानम् इत्युक्तं। तस्य लक्षणम् एवमस्ति, सदसद्भ्याम् अनिर्वचनीयम्। अज्ञानम् अस्माभिः अनिर्वचनीयम् इत्युच्यते। अनिर्वचनीयं नाम यस्य निर्वचनं कर्तुं न शक्यते, तत् अनिर्वचनीयं। निर्वचनं नाम निर्वचनं कथं क्रियते? सत् इति वा अथवा असद् इति वा निर्वचनं क्रियते। घटः सन्, घटः अस्ति इति घटस्य निर्वचनं क्रियते, अथवा गगनकुसुमम् असत् इति सद्रूपेण वा असद्रूपेण वा सर्वेषां वस्तूनां निर्वचनं क्रियते। किन्तु अज्ञानस्य सद्रूपेण वा असद्रूपेण वा निर्वचनं कर्तुं न शक्यते इति कारणात् तत्
अनिर्वचनीयम् इत्युच्यते। सदसद्भ्याम् अनिर्वचनीयम्, सद्रूपेण वा असद्रूपेण वा निर्वचनं कर्तुं न शक्यते, अतः अज्ञानम् अनिर्वचनीयम्। इदानीम् अज्ञानं सत् इति यदि वदामः, सत् इत्यस्य अर्थः मया पूर्वमेव उक्तः। सत् नाम त्रिकालबाध्यं, कालत्रयेपि यस्य बाधः न भवति, तादृशं सत् इत्युच्यते। तत् केवलं ब्रह्ममात्रं भवति, अन्यत् किमपि सत् इति वक्तुं न शक्यते। अतः अज्ञानमपि निवर्तते। ब्रह्मज्ञानेन अज्ञानस्य बाधः भवति, निवृत्तिः भवति इति कारणात् अज्ञानं सत् इति वक्तुं न शक्यते। तर्हि असत् इत्यपि वक्तुं न शक्यते। यथा गगनकुसुमं, कदापि गगनकुसुमस्य प्रतीतिः न भवति, तद्वत् अज्ञानस्य प्रतीतिः न भवति इति नास्ति। अज्ञानम् अस्माभिः अनुभूयते। अहमज्ञः इति अस्माभिः अज्ञानस्य अनुभवः, अज्ञानम् अनुभूयते, अतः अज्ञानं नास्ति इति वक्तुं न शक्यते। तेन असदित्यपि वक्तुं न शक्यते। तर्हि अज्ञानम् अनिर्वचनीयम्। एवं प्रपञ्चः अपि अनिर्वचनीयः। सद्रूपेण वा असद्रूपेण वा प्रपञ्चस्य निर्वचनं न कर्तुं न शक्यते इति कारणात् जगदपि अनिर्वचनीयम्। जगतः यत् कारणम् अज्ञानं, तदपि अनिर्वचनीयम्। अनन्तरम् अस्ति त्रिगुणात्मकम्। अज्ञानस्य त्रिगुणात्मकत्वम् उच्यते। अज्ञाने गुणत्रयमस्ति, सत्त्वगुणः, रजोगुणः, तमोगुणः इति गुणत्रयम् अस्ति इत्यतः त्रिगुणात्मकम् इत्युच्यते। ज्ञानविरोधी, पुनः ज्ञान अज्ञानयोः परस्पर विरोधः अस्ति। यथा अंधकारस्य निवृत्तिः प्रकाशेन भवति, तद्वत् ज्ञानेन अज्ञानस्य निवृत्तिः भवति। ज्ञानाज्ञानयोः परस्पर विरोधः अस्ति इति कारणात् ज्ञानविरोधी इति अज्ञानम् उच्यते। पुनः भावरूपम् इति शब्दः अस्ति। तार्किकादयः अज्ञानस्य भावरूपत्वं नाङ्गीकुर्वन्ति, किन्तु तस्य अत्र निराकरणं कृतं। ज्ञानस्य अभावः अज्ञानम् इति अन्ये केचन दार्शनिकाः कथयन्ति। न ज्ञानम् अज्ञानम् अथवा ज्ञानाभावः अज्ञानम् इति, किन्तु अत्र भावरूपत्वम् अस्माभिः स्वीक्रियते। न ज्ञानमिति नकारेण अत्र अभावः न विवक्षितः, किन्तु अन्यत् इत्यर्थः। ज्ञानात् भिन्नं किञ्चित् अज्ञानं, तस्य भावरूपत्वम् अस्माभिः अङ्गीक्रियते। यत्किञ्चिदिति वदन्ति। यत्किञ्चित् तत् इदमित्थमिति वक्तुं न शक्यते। किञ्चित् इत्यनेन पूर्वं यत् अनिर्वचनीयत्वं सूचितं, तदेव अत्र पुनः विवक्षितं। भावरूपं यत्किञ्चित् इति वदन्ति इति अज्ञानस्य विषये एवं शास्त्रकाराः वदन्ति इति ग्रन्थकारैः उक्तं। पुनः अत्र अनुभवः अपि प्रमाणं भवति। अहमज्ञः इत्यादि अनुभवात् अज्ञानम् अस्माभिः अनुभूयते। अहमज्ञः, माम् अहं न जानामि इत्यादि रूपेण अज्ञानम् अस्माभिः अनुभूयते। अतः अनुभवप्रमाणेनापि अज्ञानम् अस्ति इति अङ्गीकर्तव्यम्। पुनः अत्र श्रुतिप्रमाणमपि दर्शितं। देवात्मशक्तिं स्वगुणैः निगूढाम्। आत्मनः अथवा परमात्मनः शक्तिः इति पदेनापि अज्ञानमुच्यते। स्वगुणैः निगूढाम् इति अत्र गुणाः अपि अज्ञाने सन्ति इति अस्मिन् श्रुतिवाक्ये सूचितम्। एवम् अत्र ग्रन्थकारैः अध्यारोपः कः इति आदौ उक्तः। पुनः अज्ञानस्य लक्षणमपि प्रतिपादितम्। अग्रे अज्ञानस्य भेदः उच्यते। इदमज्ञानं समष्टिव्यष्ट्यभिप्रायेण एकमनेकमिति च व्यवह्रियते। यद्यपि अज्ञानम् एकमेव, तथापि अत्र समष्टिव्यष्ट्यभिप्रायेण एकम् अज्ञानम् इत्युच्यते। व्यष्ट्यभिप्रायेण अनेकम् इति व्यवह्रियते। समष्टि इत्युक्ते समुदायः, समूहः इत्यर्थः। अत्र दृष्टान्तोऽपि अग्रे अस्ति, तेन स्पष्टं भवति। तथा हि यथा वृक्षाणां समष्ट्यभिप्रायेण वनमित्येकत्वव्युपदेशः, यथा वा जलानां समष्ट्यभिप्रायेण जलाशय इति दृष्टान्तः उक्तः। यथा वृक्षाणां समुदाय समष्ट्यभिप्रायेण वनम् इति एकत्वोपदेशः। वनमिति एकत्वं, बहुत्वं तु नास्ति।
बहवः वृक्षाः भवन्ति, किन्तु वृक्षाणां समूहः वनम् इत्युच्यते। एवं समष्ट्यभिप्रायेण वनम् इति एकत्वोपदेशः। यथा वा जलानां बहु यथा जलानां समष्ट्यभिप्रायेण जलाशयः इति एकत्वोपदेशः भवति, तद्वत् अज्ञानस्यापि समष्ट्यभिप्रायेण एकत्वोपदेशः तदुच्यते। तथा नानात्वेन प्रतिभासमानानां जीवगत अज्ञानानां समष्ट्यभिप्रायेण तदेकत्वोपदेशः इति। इदानीं जीवाः, वयं सर्वेपि जीवाः, जीवाः बहवः सन्ति। यद्यपि अत्र पुनः विषयत्रयमस्ति, ब्रह्म तो ब्रह्मचैतन्यम्, ईश्वरचैतन्यम् एवं जीवचैतन्यम् इति चैतन्यत्रयमुच्यते। यद्यपि चैतन्यम् एकमेव, यत् अस्माभिः ब्रह्म इत्युच्यते, यस्य ज्ञानात् मोक्षः, तत् ब्रह्मशब्देन उच्यते। तत् शुद्धं चैतन्यं, तत् निर्गुणं, निर्विशेषं, निर्धर्मकं, निरवयवं, निष्क्रियम् इत्यादि रूपेण यत् चैतन्यम् उच्यते, तत् शुद्धं चैतन्यं, तत् प्रायः ब्रह्मशब्देन उच्यते। पुनः ईश्वरचैतन्यम् इत्यस्ति। ईश्वरः यद्यपि कल्पितः, उपाधिसम्बन्धात् ईश्वरः इत्युच्यते। चैतन्यम् एकमेव, चैतन्यस्य यदा मायया सह सम्बन्धः भवति तदानीं मायावच्छिन्नं चैतन्यम् ईश्वरः इत्युच्यते। मायाविशिष्टं चैतन्यम् ईश्वरः इति। पुनः जीवः इति अस्ति, अन्तःकरणावच्छिन्नं चैतन्यं जीवः इति। अन्तःकरणस्य सम्बन्धः यदा चैतन्यस्य भवति, अन्तःकरणेन सह सम्बन्धः भवति, तादृश अन्तःकरणविशिष्टं चैतन्यं जीवः इत्युच्यते। अत्र केवलम् अन्तःकरणमेव जीवस्य उपाधिः इति नास्ति, शरीरं पुनः अज्ञानमपि उपाधिः भवति, किन्तु ईश्वरस्य केवलम् अज्ञानम् उपाधिरूपेण भवति, तस्य शरीरं वा इन्द्रियाणि वा अन्तःकरणादिकं न भवति। एवम् एकस्यैव चैतन्यस्य उपाधिसम्बन्धात् ब्रह्म यदि उपाधिः न भवति, शुद्धं नाम केवलम् अन्येन केनापि सम्बद्धं न भवति, तादृशं शुद्धं चैतन्यं ब्रह्म इत्यर्थः। यदा मायया सह सम्बन्धः भवति तदानीम् ईश्वरः इत्युच्यते। अन्तःकरणादिना यदा सम्बन्धः भवति तदानीं जीवः इत्युच्यते। अत्र मायायाः निवृत्तिः ब्रह्मज्ञानेन भवति, अतः ततः परम् ईश्वरः न भवति। पुनः अन्तःकरणादिकं तु जडं, यदा संसारनिवृत्तिः भवति तदानीम् अन्तःकरणादिभिः सम्बन्धः जीवस्य न भवति, तदानीं जीवः अपि शुद्धचैतन्यमेव भवति। यदा माया न भवति तदानीमपि ईश्वरः शुद्धचैतन्यमेव भवति। एवम् ईश्वरः अपि कल्पितः, जीवः अपि कल्पितः, चैतन्यम् एकमेव, तत् निर्गुणं ब्रह्म, शुद्धं ब्रह्म, तस्य ज्ञानादेव मोक्षः भवति। तदेव ब्रह्म वेदान्तशास्त्रस्य विषयः। अत्र किमुक्तं, नानात्वेन प्रतिभासमानानां जीवगत अज्ञानानाम्। इदानीं जीवस्य बहुत्वम् अस्माभिः लोके दृष्टं। बहवः जीवाः सन्ति, तत्र कारणं बहूनि अन्तःकरणानि सन्ति। अन्तःकरणावच्छिन्नं चैतन्यं जीवः, अन्तःकरणानि बहूनि सन्ति, शरीराणि बहूनि सन्ति, अतः अन्तःकरणादीनां बहुत्वात् जीवस्यापि बहुत्वव्यवहारः। तेन सर्वेषु अपि जीवेषु, जीवाः नाम संसारिणः, सर्वेपि अज्ञानिनः, अतः सर्वेषु अपि जीवेषु अज्ञानमस्ति। तेन अज्ञानस्य अनेकत्वं भवति। यद्यपि अज्ञानमपि एकमेव, किन्तु नानात्वेन प्रतिभासमानानां जीवगत अज्ञानानां, जीवानां बहुत्वात् तत्र विद्यमानानाम् अज्ञानानामपि बहुत्वं भवति। तेन समष्ट्यभिप्रायेण तदेकत्वोपदेशः। एवं वेष्ट्यभिप्रायेण अज्ञानस्य अनेकत्वं, तस्यैव पुनः समष्ट्यभिप्रायेण एकत्वोपदेशः। तत्र श्रुतिप्रमाणमस्ति अजामेकाम् इत्यादि श्रुतेः। अजा इत्यनेन अत्र स्त्रीलिङ्ग शब्दः प्रयुक्तः। अजा इत्यनेन माया उच्यते, पुनः एकाम् इति मायायाः एकत्वम् उक्तम्। इयं
समष्टिः उत्कृष्टोपाधितया विशुद्धसत्त्वप्रधाना इति यत् समष्ट्यभिप्रायेण यत् एकम् अज्ञानम् इत्युच्यते तत् ईश्वरस्य उपाधिः। पञ्चदशी ग्रन्थः कश्चन प्रसिद्धः ग्रन्थः वर्तते, तत्र प्रकृतिः विविधा इत्युच्यते, माया अविद्या च इति। तत्र मायायाः लक्षणमुक्तं विशुद्धसत्त्वप्रधाना माया, मलिनसत्त्वप्रधाना अविद्या इति। तत्र मायाशब्दः अपि उक्तः, अविद्याशब्दः अपि उक्तः। अत्र केवलम् अज्ञानम् इति शब्दः वर्तते। अज्ञानमेव यदा विशुद्धसत्त्वप्रधाना इति उच्यते तदानीं माया इत्युच्यते। एतत् मायायाः लक्षणं। माया ईश्वरस्य उपाधिः भवति। पूर्वमेव उक्तम् अज्ञानं त्रिगुणात्मकमिति। अज्ञाने गुणत्रयं भवति, किन्तु सत्त्वगुणस्य यदा प्राधान्यं भवति इतरयोः गुणयोः द्वयोः गुणयोः रजोगुण तमोगुणयोः यदा गौणत्वं भवति तदानीं विशुद्धसत्त्वप्रधाना यदा भवति तदानीं प्रकृतिः विशुद्धसत्त्वप्रधाना यदा भवति तदानीं माया इत्युच्यते। एषा माया ईश्वरस्य उपाधिः। तदत्र उक्तम् एतदुपहितं चैतन्यम्। यत् समष्ट्यभिप्रायेण अज्ञानमुच्यते तदुपहितं चैतन्यं सर्वज्ञत्व सर्वेश्वरत्व सर्वनियन्तृत्वादिगुणकम् अव्यक्तम् अन्तर्यामी जगत्कारणम् ईश्वर इति च व्यपदिश्यते सकल अज्ञान अवभासकत्वात् इति। अत्र ईश्वरस्य स्वरूपम् उक्तम्। ईश्वरः कः इति चेत् एतादृश अज्ञान उपहितं चैतन्यम्। अज्ञानम् ईश्वरस्य उपाधिः भवति। अज्ञाने उपहितं यत् चैतन्यं तादृशं चैतन्यम् ईश्वरः इत्युच्यते। ईश्वरः सगुणः। निर्गुणं ब्रह्म शुद्धं चैतन्यं, किन्तु ईश्वरस्य गुणाः सन्ति। सगुणब्रह्म ईश्वर इति वक्तुं शक्यते। तस्य गुणाः अत्र उक्ताः। सर्वज्ञत्व सर्वेश्वरत्व। सर्वज्ञत्वम् ईश्वरस्य कश्चन गुणः। सर्वं जानाति, अतीतं वा अनागतं वा अथवा वर्तमाने विद्यमानं सर्वमपि सः जानाति इति कारणात् सर्वविषयकं ज्ञानम् ईश्वरस्य सर्वदा भवति इति सः सर्वज्ञः। सर्वेश्वरत्व सर्वनियन्तृत्व। सर्वेश्वरत्वं सः फलदाता भवति। सर्वेषां कर्मानुसारेण फलम् ईश्वर एव ददाति। अतः सर्वेश्वरत्वं सर्वनियन्तृत्वं सर्वेषाम् अथवा प्रपञ्चस्यैव सः नियामकः भवति इत्यादि गुणकम् अव्यक्तम् अन्तर्यामी। अन्तर्यामी इति शब्देन ईश्वरः यद्यपि अस्माकं शरीरे एव भवति, अस्माकं हृदि ईश्वरः भवति, अन्तः स्थित्वा अस्माकं नियमनम् ईश्वरः करोति। अतः अन्तर्यामी इति शब्देनापि ईश्वरः उच्यते। जगत्कारणम् एष एव ईश्वरः जगतः कारणम्। शुद्धं चैतन्यं यत् ब्रह्म तत् निष्क्रियं, तस्य जगत्कारणत्वं नास्ति, किन्तु ईश्वरः जगत्कर्ता। जगतः सृष्टिम् ईश्वर एव करोति। अतः जगत्कारणम् ईश्वरः इति व्यपदिश्यते सकल अज्ञान अवभासकत्वात्। सकल अज्ञान अवभासकः अयम् ईश्वरः भवति। एवं ईश्वरः अत्र उक्तः। यः सर्वज्ञः सर्वविद् इति श्रुतिः अत्र प्रमाणं भवति। अग्रे पङ्क्तिः एवमस्ति। ईश्वरस्य इयं समष्टिः अखिलकारणत्वात् कारणशरीरम् आनन्दप्रचुरत्वात् कोशवदाच्छादकत्वाच्च आनन्दमयकोशः सर्वोपरमत्वात् सुषुप्तिः अत एव स्थूलसूक्ष्मप्रपञ्चलयस्थानमिति च उच्यते। अत्र अज्ञानं यत् ईश्वरस्य उपाधिः इत्युक्तं तस्य विषये उच्यते। ईश्वरस्य इयं समष्टिरूपं यत् अज्ञानम् अखिलकारणत्वात् कारणशरीरम्। अज्ञानमेव कारणशरीरम् इत्युच्यते। अज्ञानं जगतः उपादानकारणं भवति। अग्रे सृष्टिविचारः वर्तते। अज्ञानम् उपादानकारणं जगतः कारणम् इति अज्ञानम् इति उक्तत्वात् तत् कारणशरीरम् इति शब्देनापि उच्यते। जीवस्य शरीरत्रयं भवति, स्थूलशरीरं, सूक्ष्मशरीरं, कारणशरीरम् इति।
शरीराणां विषयेपि अग्रे विचारः अस्ति। तत्र यत् कारणशरीरमस्ति तत् अज्ञानं, स्थूल सूक्ष्म शरीरयोः कारणत्वात् तत् कारणशरीरमित्युच्यते। एवम् आनन्दमयकोशः इति कोशाणां विषयेपि अग्रे विचारः वर्तते। कोशः नाम आच्छादकः इत्यर्थः। कोशः, कोशस्य अन्तः किमस्ति इति अस्माभिः ज्ञातुं न शक्यते, द्रष्टुं न शक्यते। कोशः नाम आच्छादकः। अत्र अज्ञानमपि ब्रह्मणः स्वरूपम् आच्छादयति, अतः अज्ञानं कोशः इत्युच्यते। अत एव अस्माभिः सच्चिदानन्दस्वरूपः आत्मा नानुभूयते, यतः सः अज्ञानेन आवृतः इति कारणात्। एवं कोशः भवति सर्वोपरमत्वात् सुषुप्तिः। पुनः जीवस्य अवस्थात्रयमस्ति, जाग्रदवस्था, स्वप्नावस्था, सुषुप्त्यवस्था इति। यदा सुषुप्त्यवस्था भवति, गाढनिद्रा इत्युच्यते, तदानीम् अन्येषां सर्वेषामपि लयः अज्ञाने भवति। अज्ञानं तदानीं सूक्ष्मरूपेण भवति, तदानीं कारणशरीरं भवति। तदानीं बाह्यप्रपञ्चस्य अनुभवः न भवति, जीवः स्वस्वरूप आनन्दं तदानीम् अनुभवति। अत एव सुषुप्त्यवस्थायाम् अस्माभिः आनन्दः अनुभूयते, सुखम् अनुभूयते, किन्तु तत्र सूक्ष्मरूपेण अज्ञानमपि भवति। अतः सुषुप्तिः इति शब्देनापि अज्ञानमुच्यते। सर्वेषाम् उपरमः तत्र लयः तस्मिन् समये अज्ञाने भवति। एवं स्थूल सूक्ष्म प्रपंच लयस्थानं, सूक्ष्म प्रपंचस्य तथा स्थूल प्रपंचस्य विषयः विचारः अग्रे ग्रन्थकारैः कृतः। तयोः प्रपंचयोः लयस्थानमपि इदम् अज्ञानम्। एवम् अत्र समष्टिरूपम् अज्ञानमुक्तम्। अनन्तरमस्ति व्यष्टिरूपम् अज्ञानं। यथा वनस्य व्यष्ट्यभिप्रायेण वृक्षाः इति अनेकत्व उपदेशः, यथा वा जलाशयस्य व्यष्ट्यभिप्रायेण जलानि इति एवं दृष्टान्तद्वयमुक्तं। तथा अज्ञानस्यापि व्यष्ट्यभिप्रायेण तदनेकत्व उपदेशः। यदा जीवाः बहवः सन्ति इति कारणात् तत्र अनेकत्वोपदेशः अज्ञानस्य भवति। यथा वनमिति एकत्वोपदेशः, वृक्षाः इति अनेकत्वोपदेशः, तद्वत् अज्ञानस्यापि अनेकत्वोपदेशः भवति व्यष्ट्यभिप्रायेण। तत्रापि श्रुतिप्रमाणमुक्तम्, इन्द्रो मायाभिः पुरुरूप ईयते इति कश्चन किञ्चित् वाक्यमस्ति। इन्द्रः नाम परमात्मा, मायाभिः इति अत्र बहुवचनप्रयोगः कृतः, अतः मायायाः अनेकत्वमपि अस्ति इति अनेन वाक्येन ज्ञायते। अत्र पुनः अत्र व्यस्तसमस्तव्यापित्वेन व्यष्टिसमष्टिता व्यपदेशः। इयं व्यष्टिः निकृष्टोपाधितया मलिनसत्त्वप्रधाना। मलिनसत्त्वप्रधाना अविद्या इत्युच्यते। पूर्वं विशुद्धसत्त्वप्रधाना इत्युक्तम्, इदानीं मलिनसत्त्वप्रधाना इत्युच्यते। यदा सत्त्वगुणः कलुषितः भवति, रजोगुणेन तमोगुणेन च कलुषितः भवति, तदानीं मलिनसत्त्वप्रधाना प्रकृतिः भवति, सा अविद्या इत्युच्यते। इयम् अविद्या जीवस्य उपाधिः भवति। एतदुपहितं चैतन्यम् अल्पज्ञत्व अनीश्वरत्वादिगुणकं प्राज्ञ इत्युच्यते। एक अज्ञान अवभासकत्वात्। प्राज्ञः इत्यनेन प्रकृष्टेन अज्ञः प्राज्ञः जीवः इत्यर्थः। एतदुपहितं चैतन्यं प्राज्ञः, तस्य लक्षणमपि उक्तम्, अल्पज्ञत्व अनीश्वरत्वादि गुणकं गुणकः अयं प्राज्ञः भवति। अयम् अल्पज्ञः, अल्पशक्तः, पुनः अनीश्वरत्वम् इत्यादि गुणाः अपि जीवस्य अत्र उक्ताः। एवम् अज्ञानस्य भेदद्वयम् अत्र प्रतिपादितम्। अग्रे कश्चन विचारः अस्ति, समष्टि व्यष्ट्योः ईश्वर प्राज्ञयोः अभेदत्वं च तदानीम् एतौ ईश्वर प्राज्ञौ चैतन्य प्रदीप्ताभिः अतिसूक्ष्माभिः अज्ञानवृत्तिभिः आनन्दम् अनुभवतः आनन्दभुक् चेतोमुखः प्राज्ञः इति श्रुतेः सुखमहमस्वाप्सं न किञ्चिदवेदिशमिति उत्थितस्य परामर्शोपपत्तेश्च। अत्र मया पूर्वमेव उक्तं, ब्रह्ममात्रं सत्यम्, ईश्वरः अपि कल्पितः, जीवोऽपि कल्पितः, उपाधिसम्बन्धात् जीवः ईश्वरः इति भेदव्यवहारः।
यदा प्रलयः भवति तदानीं ईश्वरस्य उपाधिभूतस्य अज्ञानस्य अभावात् ईश्वरः ब्रह्मैव भवति, ब्रह्म सुखस्वरूपं, ब्रह्म परमात्मा आनन्दस्वरूपः, अतः ईश्वरोऽपि तदानीम् आनन्दस्वरूपेव भवति। एवं सुषुप्त्यवस्थायामपि जीवस्य उपाधिभूतानां शरीर अन्तःकरणादीनां लयः भवति इति कारणात् तदानीं जीवोऽपि ब्रह्मणि लीनः भवति, अतः जीवोऽपि सुषुप्त्यवस्थायाम् आनन्दम् अनुभवति। अत्र कश्चन प्रश्नः, यदा प्रलये वा अथवा सुषुप्तौ वा यदा आनन्दानुभवः भवति तदानीम् अन्तःकरणवृत्तयः न भवन्ति, अन्तःकरणवृत्तीनाम् अभावे आनन्दानुभवः कथं भवति इति प्रश्नः। अन्तःकरणवृत्तिः इत्युक्ते वृत्तिः नाम परिणामः इत्यर्थः। इदानीं यदा वयं चक्षुरिन्द्रियेण घटं पश्यामः तदानीम् इन्द्रियविषयोः सन्निकर्षः भवति। यदा सन्निकर्षः भवति तदानीम् अन्तःकरणं चक्षुरिन्द्रियद्वारा घटदेशं गत्वा विषयदेशं गत्वा विषयाकारेण परिणमते। एवम् अन्तःकरणस्य विषयाकारेण परिणामः वृत्तिः इत्युच्यते। तया वृत्त्या अयं घटः इति घटज्ञानं भवति। एवं सुखं दुःखं सर्वमपि अन्तःकरणवृत्त्या अनुभूयते, घटपटादीनां ज्ञानम् अन्तःकरणवृत्त्या भवति इति वेदान्तशास्त्रे प्रक्रिया वर्तते। किन्तु सुषुप्त्यवस्थायाम् अन्तःकरणवृत्तयः न भवन्ति, तदानीं बाह्यविषयाः अपि न भवन्ति, अन्तःकरणमपि न भवति। एवमेव प्रलयेपि अन्तःकरणवृत्तयः न भवन्ति, तथापि तदानीम् आनन्दानुभवः कथं भवति इति प्रश्नः। तदर्थमत्र उच्यते तदानीम् एतौ ईश्वरप्राज्ञौ, तदानीमित्यनेन प्रलयावस्थायाम् अथवा सुषुप्तौ ईश्वरप्राज्ञौ जीवः तथा ईश्वरः चैतन्यप्रदीप्ताभिः अतिसूक्ष्माभिः अज्ञानवृत्तिभिः, तदानीम् अन्तःकरणवृत्तयः न भवन्ति चेदपि अज्ञानवृत्तयः भवन्ति, अतः अज्ञानवृत्तिभिः तदानीम् आनन्दम् अनुभवतः। ब्रह्मणः स्वरूपभूतम् आनन्दं जीवः अपि अनुभवति, तथैव ईश्वरोऽपि अनुभवति इति तत्र प्रमाणमपि दर्शितम्। आनन्दभुक् चेतोमुखः प्राज्ञः इति। पुनः अस्माकम् अनुभवोऽपि अत्र प्रमाणं, सुखमहम् अस्वाप्सं न किञ्चिदवेदिशम्। यदा कश्चित् उत्थितः भवति, जाग्रदवस्थां प्राप्नोति, तदानीं सुषुप्तेः सः परामर्शं करोति, सुखमहम् अस्वाप्सं न किञ्चिदवेदिशम्। न किञ्चिदवेदिशम् इति तदानीम् अज्ञानम् अनुभूतम् इत्यपि ज्ञायते। अहं किमपि न ज्ञातवान्, सम्यक् निद्रां कृतवान् इति, सुखेन निद्रां कृतवान् इति सुखमपि सुषुप्तौ अनुभूयते, पुनः अज्ञानमपि तदानीम् अनुभूयते इति अस्माकम् अनुभवः प्रमाणम्। अनयोः समष्टिवेष्ट्योः वनवृक्षयोरिव जलाशयजलयोरिव अभेदः। अत्र एवं समष्टिवेष्ट्योः अभेदः भवति, यथा वनवृक्षयोः अभेदः। वनमित्युच्यते चेदपि वनमित्यनेन सर्वेपि वृक्षाः अन्तर्भवन्ति, अथवा सर्वेपि वृक्षाः वनमित्यपि वक्तुं शक्यते। एवं वनवृक्षयोः यथा अभेदः, अथवा जलाशयजलयोः यथा अभेदः, तद्वत् अत्र अज्ञानयोः अपि अभेदः, समष्टिवेष्ट्यज्ञानयोः अभेदः। एवं अज्ञानयोः अत्र अभेदः, अज्ञानम् एकमेव इति कारणात् एतदुपहितयोः ईश्वरप्राज्ञयोः अपि। यदि अज्ञानयोः उपाधिभूतयोः अज्ञानयोः अभेदः, तर्हि तदुपहितयोः ईश्वरप्राज्ञयोः अपि अभेदः भवति। यथा अत्रापि दृष्टान्तः उच्यते, वनवृक्षावच्छिन्न आकाशयोः इव जलाशय जलगत प्रतिबिम्ब आकाशयोः इव वा अभेदः एष सर्वेश्वर इत्यादि श्रुतेः। यथा वनवृक्षावच्छिन्न आकाशः, वनावच्छिन्नः आकाशः, वृक्षावच्छिन्नः आकाशः इति उपाधिसम्बन्धात् आकाशस्य भेदः अपि भवति। एवमेव यदा उपाधिसम्बन्धमन्तरेण, उपाधिसम्बन्धस्य यदि परामर्शः
उपादेः परामर्शः यदि न क्रियते तर्हि आकाशः एक एव। एवमेव जलाशये जलगतप्रतिबिम्बाकाशयोः, जलाशयेऽपि आकाशस्य प्रतिबिम्बः भवति, पुनः जलबिन्दुषु अपि आकाशस्य प्रतिबिम्बः भवति। उभयत्रापि विद्यमानः आकाशः वस्तुतः एक एव। एवम् आकाशस्य यथा अभेदः तद्वदत्र जीवेश्वरयोः अपि अभेदः भवति। अनन्तरं तुरीयचैतन्यम् इति कश्चन विषयः वर्तते। वनरुक्ष तदवच्छिन्न आकाशयोः जलाशय जलतद्गतप्रतिबिम्बाकाशयोर्वा आधारभूत अनुपहित आकाशवत् अनयोः अज्ञान तदुपहितचैतन्ययोः आधारभूतं यदनुपहितं चैतन्यं तत् तुरीयमित्युच्यते। तुरीयं चैतन्यम् इति, तुरीयम् इति शब्दस्य चतुर्थम् इत्यर्थः। अत्र चतुर्थम् इति अज्ञानमस्ति, पुनः ईश्वरः अस्ति, जीवः अस्ति, एवम् एतत् त्रयम्, एतदतिरिच्य यत् चैतन्यमस्ति शुद्धं चैतन्यं तत् चतुर्थं भवति। अतः तत् तुरीयं चैतन्यम् इत्युच्यते। तत् शुद्धं चैतन्यम् अत्र तुरीयचैतन्यम् इत्यनेन उच्यते। तस्य वर्णनं क्रियते वनरुक्ष तदवच्छिन्न आकाशयोः। एवमेव जलाशय जल तद्गत प्रतिबिंब आकाशयोर्वा आधारभूत अनुपहित आकाशवत्। इदानीं वने वनावच्छिन्न आकाशः भवति, पुनः वृक्षावच्छिन्न आकाशः इति भवति। तयोः आकाशयोः आधारभूतः कश्चन अत्र अनवच्छिन्नः, वनेन वा वृक्षेण वा अनवच्छिन्नः कश्चन आकाशः भवति। सः आधारभूतः महाकाशः इत्युच्यते। एवमेव अत्र जलाशयेऽपि आकाशस्य प्रतिबिम्बः भवति, जलबिन्दुषु अपि आकाशस्य प्रतिबिम्बः भवति। तयोः प्रतिबिम्बयोः आधारभूतः यः बिम्बभूतः आकाशः भवति सः अनुपहितः भवति, तस्य उपाधिसम्बन्धः न भवति। इदानीं जले आकाशस्य प्रतिबिम्बः भवति, यः बिम्बभूतः आकाशः भवति तस्य जलेन सह सम्बन्धः न भवति, यः प्रतिबिम्बः भवति तस्यैव जलेन सह सम्बन्धः भवति। एवम् अत्रापि अनुपहितः कश्चन आधारभूतः आकाशः भवति। तद्वत् अत्र जीवेश्वरयोः अपि आधारभूतं यत् चैतन्यमस्ति तत् तुरीयं चैतन्यम् इत्युच्यते। इदानीं शुद्धं चैतन्यं बिम्बभूतं चैतन्यं, तस्यैव चैतन्यस्य विद्यायां प्रतिबिम्बः भवति चेत् ईश्वरः इत्युच्यते। अंतःकरणे प्रतिबिम्बः भवति चेत् जीवः इत्युच्यते। एवं प्रतिबिम्बरूपयोः जीवेश्वरयोः आधारभूतं यत् अनुपहितम्, अनुपहितं नाम तस्य उपाधिसम्बन्धः नास्ति, अंतःकरणेन वा अथवा मायया सह तस्य सम्बन्धः नास्ति। अतः तत् अनुपहितं बिम्बभूतं शुद्धं चैतन्यं, तादृशं चैतन्यम् आधारभूतं भवति। बिम्बभूतं चैतन्यं भवति चेदेव तस्य प्रतिबिम्बः अन्यत्र भवितुमर्हति। अतः तत् आधारभूतं यद् अनुपहितं चैतन्यं तत् तुरीयं चैतन्यं, तदेव शुद्धं चैतन्यं, तदेव अत्र वेदान्तशास्त्रे प्रतिपाद्यं भवति। तस्य ज्ञानादेव मोक्षः भवति। तत्र श्रुतिप्रमाणं दर्शितं शिवमद्वैतं चतुर्थं मन्यन्ते इति। तदेव अद्वैतं शिवं मङ्गलरूपं सुखरूपं चतुर्थं चैतन्यम् इत्यर्थः। इदमेव तुरीयं शुद्धचैतन्यम् अज्ञानादि तदुपहितचैतन्याभ्यां तप्त अयः पिण्डवत् अविविक्तं सत् महावाक्यस्य वाच्यं विविक्तं सत् लक्ष्यमिति तोच्यते। महावाक्यार्थ विचारः अग्रे वर्तते। अत्र तत्त्वमसि इत्यादि महावाक्यानि सन्ति। महावाक्यं किं, महावाक्यानि कानि इति वयम् अग्रे पश्यामः। अत्र अन्तिमः कश्चन विषयः अज्ञानस्य शक्तिद्वयं वर्तते। अस्य अज्ञानस्य आवरणविक्षेपनामकम् अस्ति शक्तिद्वयम्। अज्ञानस्य लक्षणम् उक्तं पूर्वं, पुनः अज्ञानस्य भेदः उक्तः। इदानीम् अज्ञानस्य शक्तिद्वयम् उच्यते, आवरणशक्तिः विक्षेपशक्तिः इति। तत्रादौ आवरणशक्तिः का इत्युच्यते। आवरणशक्तिस्तावत् अल्पोऽपि मेघः
अनेकयोजनायतम् आदित्यमण्डलम् अवलोकयितृ नयनपथ विधायकतया यथा आच्छादयतीव तथा अज्ञानं परिच्छिन्नमपि अपरिच्छिन्नम् असंसारिणम् अवलोकयितृ बुद्धिविधायकतया आच्छादयतीव तादृशं सामर्थ्यम्। आवरणशक्तिः का इति उच्यते। आदौ कश्चन दृष्टान्तः उक्तः। अल्पोऽपि मेघः अनेकयोजनायतम् आदित्यमण्डलम् अवलोकयितृ नयनपथविधायकतया आवरणशक्त्या अज्ञानं सर्वम् आच्छादयति। यथा इदानीं कश्चित् भूमौ स्थित्वा सूर्यं पश्यति, किन्तु सूर्यः बृहदाकारकः भवति, किन्तु मध्ये यदि कश्चित् मेघः भवति, मेघः यद्यपि अल्पः, सूर्यपरिमाणापेक्षया मेघः अल्पः, किन्तु तादृशः अल्पः अपि मेघः यथा अवलोकयितृ सूर्यम् अवलोकयितृ नयनपथविधायकतया दृष्टिपथस्य विधायकतया आच्छादकतया यथा सूर्यम् आच्छादयति, नाम सूर्यस्य आवरणरूपेण मेघः भवति, तद्वत् अज्ञानमपि ब्रह्मस्वरूपम् आच्छादयति। अत्र अज्ञानं परिच्छिन्नं, किन्तु ब्रह्म अपरिच्छिन्नं। तादृशम् अपरिच्छिन्नमपि ब्रह्म अवलोकयितृ बुद्धिविधायकतया अस्माभिः ब्रह्मस्वरूपं ज्ञातुं न शक्यते। अहं ब्रह्मास्मि अथवा अहं सच्चिदानन्दस्वरूपः इति अस्माकं ज्ञानं न भवति। तत्र कारणम् अज्ञानम्। अस्माकं बुद्धिः अज्ञानेन आवृता अथवा ब्रह्मस्वरूपम् अज्ञानेन आवृतम् इति कारणात् ब्रह्मणः यथार्थस्वरूपम् अस्माभिः ज्ञातुं न शक्यते। एवम् आवरणशक्त्या यावत्पर्यन्तम् अज्ञानं भवति तावत्पर्यन्तम् अस्माभिः ब्रह्मस्वरूपं नानुभूयते इति कारणात् संसारः अनुभूयते। अहं कर्ता, अहं भोक्ता इत्यादि रूपेण संसारः अनुभूयते। यदा अज्ञानस्य निवृत्तिः भवति तदानीं यथा सूर्यस्य दर्शनं मेघस्य निवृत्तौ सत्यां सूर्यस्य दर्शनं यथा भवति, तद्वत् अज्ञानं यदा निवर्तते तदानीम् अहं सच्चिदानन्दस्वरूपः, अहं ब्रह्मास्मि इति स्वस्वरूपानुभवः भवति। एवम् आवरणशक्त्या ब्रह्मणः स्वरूपम् अज्ञानम् आवृणोति। तत्र कश्चन श्लोकः अपि उक्तः। द्वितीया शक्तिः भवति विक्षेपशक्तिः। तस्याः विषये उच्यते। विक्षेपशक्तिस्तु तथा रज्ज्वज्ञानं स्व आवृतरज्जौ स्वशक्त्या सर्पादिकम् उद्भावयति, एवम् अज्ञानमपि स्व आवृतात्मनि विक्षेपशक्त्या आकाशादि प्रपञ्चादिम् उद्भावयति, तादृशं सामर्थ्यम्। विक्षेपशक्त्या अज्ञानं जगतः सृष्टिं करोति। यथा रज्ज्वज्ञानं स्व आवृतरज्जौ स्वशक्त्या सर्पादिकम् उद्भावयति। आदौ रज्जुविषयकं ज्ञानं न भवति, तत्र आवरणशक्त्या अज्ञानेन रज्जुः आवृता इति कारणात् रज्जुविषयकं ज्ञानं न भवति। पुनः सर्पज्ञानं भवति, तत् विक्षेपशक्त्या भवति। सर्पादिकम् अज्ञानमेव उद्भावयति विक्षेपशक्त्या। एवमेव अत्रापि आवरणशक्त्या ब्रह्मणः स्वरूपम् अस्माभिः न ज्ञायते, पुनः तस्मिन् ब्रह्मणि प्रपञ्चः अस्माभिः अनुभूयते, तत् विक्षेपशक्त्या अज्ञानस्य विक्षेपशक्त्या एवं प्रपञ्चः भासते। यथा रज्जौ सर्पः भासते, यथा शुक्तौ रजतं भासते, तद्वत् ब्रह्मणि अज्ञानस्य विक्षेपशक्त्या प्रपञ्चः भासते। एवम् अज्ञानवशात् अस्माभिः ब्रह्मणः स्वरूपं न ज्ञायते, तथा ब्रह्मणि प्रपञ्चः अस्माभिः अनुभूयते। एवम् अद्य समयः समाप्तः, पुनः श्वः पश्यामः। अखण्डं सच्चिदानन्दम् अवाङ्मनसगोचरम् आत्मानमखिलाधारम् आश्रये भीष्टसिद्धये। आचार्याः बहु समीचीनं व्याख्यानम् अस्माभिः श्रुतम्, अतीव आनन्देन। वदामि तत्र
यथा माया अज्ञानम् अनिर्वचनीयम् इति उच्यते, एवं तर्हि अनिर्वचनीयम् अपनिर्वचनं किं भवितुम् अर्हति? न निर्वचनं अनिर्वचनीयम् एव निर्वचनं। नाम निर्वचनं नाम सद्रूपेण वा निर्वचनं कर्तव्यम् अथवा असद्रूपेण वा निर्वचनं कर्तव्यम्। सदसद्रूपेण तु निर्वचनं कर्तुं न शक्यते, परस्परविरोधात्। इदं सदपि भवति असदपि भवति इति तु वक्तुं न शक्यते। अतः सद्रूपेण वा असद्रूपेण वा निर्वचनं क्रियते, किन्तु तथा अज्ञानस्य सद्रूपेण वा असद्रूपेण वा निर्वचनं न शक्यते इति कारणात् अनिर्वचनीयम् इत्युच्यते। अस्तु, इतोपि एकः प्रश्नः अस्ति। यथा तत्र वनवृक्षयोः अभेदः, तथा जलजलाशयोरभेदः, आकाश इत्यादीनाम् अभेदः, तर्हि अभेदे कापि प्रक्रिया विद्यते अथवा स्वयमेव अभेदः? यदा उपाधिपरामर्शः क्रियते तदानीं भेदः, उपाधिपरामर्शः यदा न क्रियते तदानीम् अभेदः। यदा उपाधिसम्बन्धः भवति, शरीरान्तःकरणादीनां सम्बन्धः भवति, तदानीं जीवः इत्युच्यते। जीवः अन्यः, परमात्मा अन्यः। यदा अस्माभिः उपासना अपि क्रियते, अहम् उपासकः, ईश्वरः उपास्यः इति भेदबुद्ध्या एव क्रियते। यदा उपाधिपरामर्शः न भवति, उपाधिसम्बन्धः न भवति, मोक्षावस्थायां तु उपाधिः न भवति, तदानीम् अभेदः। इदानीं कार्यकारणयोः अपि तथैव, घटः कार्यं, मृत्तिका कारणम् इति भेदव्यवहारोऽपि अस्ति। एवम् अभेदव्यवहारोऽपि भवितुमर्हति। मृत्तिकां विहाय घटः न भवति, मृद्व्यतिरेकेण घटः न भवति, अतः तयोः अभेदव्यवहारोऽपि भवति। अस्तु आचार्य, बहु समीचीनं, धन्यवादः महोदयः। श्वस्तन व्याख्यानमस्ति भवतामेव। ब्रह्मणः जगदभिन्न निमित्तोपादान कारणत्वम् अद्य भवद्भिः सम्यक्तया जीवस्वरूपं यः चैतन्यविशिष्ट चिदाभास अविद्योपाधिसंयुक्तः स जीव इति अविद्योपहितं चैतन्यं जीवत्वेन प्रतीयते, तथैव ईश्वरस्वरूपं चैतन्यविशिष्ट चिदाभास मायोपाधिसंयुक्तः स ईश्वरः। मायोपहितं चैतन्यम् ईश्वरत्वेन प्रसिद्धं। जीवेश्वरयोः भेदस्य कारणम् उपाधिभेदात् जीवेश्वरयोः भेददर्शनं भवद्भिः कृतम्। उपाधिनिवृत्तौ तयोः अभेददर्शनम् इत्यादि विषयेषु भवद्भिः अत्यंत सूक्ष्मतया विशेषरूपेण अस्माकं छात्राणां कृते बहु उपकारकम् अस्ति व्याख्यानम् अद्यतनम्। अद्य अस्माभिः सह तत्र व्याख्याने डॉक्टर केशव विटेल महोदय अपि अस्ति श्रोतारूपेण। अस्माकं विश्वविद्यालयस्य तु बहवः आचार्याः अस्माकं प्रतिदिनम् एतद् कार्यक्रमे आगच्छन्ति। कमलोचन आत्रेय महोदयः अस्ति, सुधाकर महोदय अस्ति, रातुल गुजरबरुआ महोदयः अपि आसीत्। सर्वेषां कृते स्वस्य छात्राणां कृते असम विश्वविद्यालयस्य छात्राः अपि अत्र युक्ताः भवन्ति। भवताम् एकलव्य परिसरतः अपि छात्राः आगच्छन्ति। सर्वेषां कृते अहं धन्यवाद ज्ञापनं करोमि। भवतां तत् एतादृश व्याख्यानं परश्व सन्ति, व्याख्यानानि सन्ति। भवन्तः बहु सम्यक्तया अस्मान् उद्बोधितवन्तः, तदर्थं पुनः एकवारं धन्यवाद ज्ञापनं करोमि। पुलकः किमपि वदन् अस्ति। अहं छात्राणां कृते वदामि ये विलम्बेन आगच्छन्ति तेषां कृते फेस्बुक मध्ये, सर्वदर्शन विभागस्य फेस्बुक पुनः यूट्यूब मध्ये अपि एतत् रिकार्डिंग भवन्ति, तत्रापि भवन्तः द्रष्टुं श्रोतुं शक्नुवन्ति। सम्यक्तया पठन्तु। एतत् सर्वं नेट् परीक्षायामपि बहु उपकारकं भविष्यति। भवतां कृते एव एषः कार्यक्रमः अस्ति। वस्तुतः एषा व्याख्यानमाला शास्त्रमन्थनम् इति नाम प्रदत्तम् अस्ति। 800 व्याख्यानानि अत्र संकल्पितानि सन्ति।
तत्र छात्राणां कृते एव एतत् एषः कार्यक्रमः अस्माकं विभागस्य विश्वविद्यालयस्य तथा नास्ति। अत्र अस्माकं विभागीय ये शोधछात्राः सन्ति, प्राक्तनछात्राः सन्ति, तेषाम् एक समिति ते एक निर्मितमस्ति, सर्वदर्शन मंथन परिषद इति। तेषामेव तस्याः समित्याः एव एते छात्राः कार्यक्रमस्य एतादृशव्याख्यानमालायाः आयोजनं कृतवन्तः सन्ति। तेषां कृते अपि अहं विभागपक्षतः स्वकीय विश्वविद्यालयपक्षतः भूरि भूरि प्रशंसनं धन्यवादज्ञापनम् अभिनन्दनं च करोमि। इदानीं पूलकः किञ्चित् वक्तुम् इच्छति चेत् वदतु। धन्यवाद महोदय। इदानीं शान्तिमन्त्रेण अस्य अनुष्ठानस्य समापनं करोमि। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामया, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। धन्यवादः। पुनः मिलामः। धन्यवादः। पुनः श्वः समयेन मिलामः। बहु बहु धन्यवादः।